नरो यत्र देवयमोपतन्ति गुरुक्रमस्य सटिबन्धुः विष्णो पदे परमे मत्सहुत्सः प्रतद्विष्णुस्तमते प्रीत्याय भृगो न देवकुचरो गिरिष्ठाः यस्यो ऋषु त्रिषु विक्रमणेषु अधिक्रियन्ति भुवनादिविश्वाः परोमात्रया तनुवा वृथा उपेते वित्तरजसे विद्या विष्णो देवत्वं परमस्य विच्छे विचक्रमे पृथिवी देशजेताम् क्षेत्राय विश्वस्मनुषेदशस्यन् ध्रुवासो अस्मदीरयोजनासा गुरुक्षितिं सुचरिवाचकारा देवं पृथिवी देशजेताम् विचक्रमे शतस्य सम्महित्वा प्रविष्णुरस्तु तव तत्सदीयान् द्वेषदुःख्यस्य स्थविरश्यनाम अतो देवा अभक्तु नो यतो विष्णुर्विचक्रमे तृतीया सप्तधामपि इदं विष्णुर्विचक्रमे त्रेधा निरदे पदं समूढमस्य वायुरे त्रीणि पदा विचक्रमे विष्णुर्गोप अदाक्षः अतो धर्माणि भावयन् विष्णोत्कर्माणि पश्यत जतो व्रतानि पश्वसे इन्द्रस्य तद्विष्णोः परमं वदतु सदा पश्यन्ति दूरयः दिवीवचं सुनादतं तद्विप्रातो विमन्यमो ध्रुवान् तत्समिन्दते विष्णोर्यत्परमं पदम् विष्णुसूक्तं समाप्तम् ओंकारबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मात् ओंकाराय नमो नमः ओंकारबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मात् ओंकाराय नमो नमः ओंकाराय नमो नमः